श्रीमद्भागवतमहापुराणम् सप्तमस्कन्धः अथ नवमोऽध्यायः। प्रह्लाद स्तुति। प्रह्लाद उवाच ब्रह्मादयस्तुरगणा मुनयोऽथ सिद्धाः सत्त्वैकतानमतयो वचसां प्रवाहैः नाराधितुं पुरुगुणैरधुनापि पेपृक् किन्तोष्टुमर्हति स मे हरिरुग्रजातिः। मन्ये धनाभिजनरूपतपश्रुतौजस्तेजः प्रभावबलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसो भक्त्या तुतोष भगवान् गजयूथपाय। विप्राद्विषड्गुणयुतादरविन्दनाभ पादारविन्दविमुखाच्वपचवरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं तु भूरिमानः। नैवात्मनः प्रभुरयन्निजलाभपूर्णो मानैजनादविदुषक् करुणो वृणीते यद्यज्जनो भगवते विदधीतमानन् तच्चात्मनि प्रतिमुखस्य यथा मुखश्रीः। तस्मादहं विगतविक्लव ईश्वरस्य सर्वात्मनामहि गृह्णामि यथा मनीषम् नीचो जया गुणविसर्गमनुप्रविष्टः पूयेत येन हि पुमाननुवर्णितेन। सर्वे यमी विधिकरास्तव सत्त्वधाम्नो ब्रह्मादयो वयमिवेश न चोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः। तद्यच्छ मन्युमसुरश्च हतस्त्वयाद्य मोदेत साधुरपि वृश्चिकसर्पहत्या लोकाश्च निर्वृतिमिताः प्रतीयन्ति सर्वे रूपं नृसिंहविभयाय जनाः स्मरन्ति। नाहं विधिं यजिततेति भयानकास्य जिह्वार्कनेत्रभ्रुकुटीरभसोऽग्रदंष्ट्रा आन्त्रस्रजः क्षतजकेसरशङ्कुकर्णान् निर्रादभीतदिविभादरिभिन्नखाग्रात्। त्रस्तोऽस्म्यहं कृपणवत्सलदुस्सहोग्र संसारचक्रकदनाग्रसतां प्रणीतः
बद्धस्वकर्मभिरुषत्तमतेऽङ्घ्रिमूलम् प्रीतोपवर्गशरणं यवसेकदानु यस्मात् प्रिया प्रियवियोगसयोगजन्म शोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तदपि दुःखमतद्धियाहम् भूमन् भ्रमामि वद मे तव दास्ययोगम् सोऽहं प्रियस्य सुहृदः परदेवताया लीलाकथास्तव नृसिंह विरेच गीताः ऐजस्तितर्म्यनुगृणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालयहं ससङ्गः बालस्य नेह शरणं पितरौ नृसिंह नार्तस्य चागदमुदन्वति मयि जतोऽनौ तप्तस्य तत्प्रतिविधिर्यैहाज्यसेष्टस्तावद्विभो तनुभृतान् त्वदुपेक्षितानाम् यस्मिन् यतो यर्हि येन च यस्य यस्मात् यस्मै यथा यदुतयस्त्वपरः परो वा भावः करोति विकरोति पृथक् स्वभावस्तैचोदितस्तदखिलं भवतः स्वरूपम् मायामनस्सृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयै यदजयार्पितषोडशारम् संसारचक्रमजकोटितरे त्वदन्यः सत्त्वं हि नित्यविजितात्मगुणस्वधाम्ना कालो वशीकृतविसृज्य विसर्गशक्तिः चक्रे विसृष्टमजयेश्वर षोडशारे निष्पीड्यमानमुपकर्ष विभो प्रपन्नम् दृष्टा मयादिविभोऽखिलधिष्ण्यपाना मायुश्रियो विभव इच्छति याय जनोऽयं ये स्मत्पितुः कुपितहासविजृम्भितभ्रू विस्फूर्जितेन लुलिता सतु ते निरस्तः तस्मादमुस्तनुभृतामहमाशिषोऽज्ञ आयुश्रियं विभवमैन्द्रियमाविरेचात् नेच्छामि ते विलुलितानुर्विक्रमेण कालात्मनोपनयमान् निजभृत्यपार्श्वम् कुत्राशिषः श्रुतिसुखा मृगतृष्णिरूपा क्वेदं कलेवरमशेषरुजाविरोहः निर्विद्यते न तु जनो यदपीति विद्वान् कामानलं मधुलवैषमयन् दुरापैः क्वाहं रजः
प्रभव ईशतमोऽधिकेऽस्मिन् जातस्सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमाया यन्मेऽर्पितः शिरसि पद्मकरः प्रसादः नैषा परावरमतिर्भवतो ननु स्याज् जन्तोर्यथात्मसुहृदो जगतस्तथापि संसेवया सुरतरोरिव ते सेवानुरूपमुदयो न परावरत्वम् एवं जनन्निपतितं प्रभवाहि कूपे कामाभिकाममनुयः प्रपतन् प्रसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतस् सोऽहं कथन्नु विसृजे तव भृत्यसेवाम् मत्प्राणरक्षणमनन्तपितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यमृतं विधातुम् खड्गं प्रगृह्य यदवोचदसद्विधित्सुस्त्वामीश्वरो मदपरो वतुकं हरामि एकस्त्वमेव जगदेतदमुष्य यत्त्वमाद्यन्तयोः पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरन्निजमाययेदन् नानेव तैरवसितस्तदनुप्रविष्टः त्वं वा इदं सदसदीश भवांस्ततोऽन्यो माया यदात्मपरबुद्धिरियं यपार्था यद्यस्य जन्मनिधनं स्थितिरीक्षणै च तद्वै तदेव वसुकालवद्दष्टितर्वोः न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनिपीतनिद्रस्तुर्ये स्थितो न तु तमो न गुणांश्च युङ्क्षे तस्यैव ते वपुरिदन्निजकालशक्त्या संचोदितप्रकृतिधर्मण आत्मगूढम् अम्भस्यनन्तशयनाद्विरमत्समाधिर्नाभिरभूत्स्वकणिका वटवन्महाब्जम् तत्सम्भवः कविरतोऽन्यदपश्यमानस्त्वां बीजमात्मनि ततं स्वबहिर्विचिन्त्य नाविन्ददब्दशतमप्सु निमज्जमानो जातेऽङ्कुरे कथमुहोपलभेतबीजम् सत्त्वात्मयो निरतिविस्मित आस्थितोऽब्जं कालेन तीव्रतपसा परिशुद्धभावः त्वामात्मनीश भुवि गन्धमिवातिशयम्
सूक्ष्मं भूतेन्द्रियाशयमये विततं ददर्श। एवं सहस्रवदनाङ्घ्रिशिरःकरोरु नासास्य कर्णनयनाभरणायुधाढ्यम् मायामयं सदुपलक्षितसन्निवेशन् दृष्ट्वा महापुरुषमाप मुदं विरेचः। तस्मै भवान् हयशिरस्तनुवै च बिभ्रत् वेदद्रुहावति बलौ मधुकैटभाख्यौ हत्वा नयच्छ्रुतिगणां स्तुरजस्तमश्च सत्त्वन्तव प्रियतमान्तनुमामनन्ति। इत्थन्नृतिर्यगृषिदेव झषावतारैः लोकान् विभावयसि हंसि जगत् प्रतीपान् धर्मं महापुरुषपासि युगानुवृत्तैः छन्नः कलौ यदभवस्त्रियुगोऽथ सत्त्वम् नैतन्मनस्तव कथासु विकुण्ठनाथ सम्प्रीयते दुरितदुष्टमसाधु तीव्रम् कामातुरं हर्षशोकभयैषणार्तन् तस्मिन् कथन्तव गतिं विमृशामि दीनः। जिह्वैकतोच्युत विकर्षति मा वितृप्ता शिष्णोन्यतस्त्वगुदरं श्रवणं कुतश्चित् घ्राणोन्यतश्च फलदृक् क्व च कर्मशक्तिर्बह्व्यः सपत्न्यैव गेहपतिर्लुनन्ति। एवं स्वकर्मपतितं भव वैतरण्या मन्योन्यजन्ममरणाशनभीतभीतम् पश्यै जनं स्वपरविग्रहवैरमैत्रम् हन्तेति पारचरपि ब्रूहि मूढमद्य। कोऽन्वत्र तेऽखिलगुरो भगवन् प्रयास उत्तारणेस्य भवसम्भवलोपहेतोः मूढेषु वै महदनुग्रहार्तबन्धो किं तेन ते प्रियजनाननुसेवतान्नः। नैवोद्विजे परदुरत्यय वैतरण्यास्त्वद्वीर्यगायनमहामृतमग्नचित्तः शोचे ततो विमुखचेतस इन्द्रियार्थ मायासुखाय भरमुद्वहतो विमूढान्। प्रायेण देवमुनयः स्वविमुक्तिकामा मौनैश्चरन्ति विजनेन परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्षैको नान्यन्त्वदस्य शरणं भ्रमतोऽनुपश्ये। यन्मयि
मैथुनादिगृहमेधिसुखं हि तुच्छम् कण्डूयैर्नेन करयोरिव दुःखदुःखम् तृप्यन्ति नेह कृपणा बहुदुःखभाजक कण्डूतिवन्मनसिजं विषहेतधीरः मौनव्रतश्रुततपोऽध्ययनस्वधर्मव्याख्यारहो जप समाधय आपवर्ग्याः प्रायः परं पुरुषते त्वजितेन्द्रियाणां वार्ता भवन्त्युत न वात्र तुदाम्भिकानाम् रूपे इमे सदसति तव वेदसृष्टे बीजाङ्कुराविव न चान्यदरूपकस्य युक्ता समक्षमुभयत्र विचिन्वते त्वां योगेन वह्निमिव दारुषु नान्यतस्यात् त्वं वायुरग्निरवनिर्वियदम्बुमात्रा प्राणेन्द्रियाणि हृदयैचिदनुग्रहश्च सर्वं त्वमेव सगुणो विगुणश्च भूमन् नान्यत्वदस्त्यपि मनोवचसा निरुक्तम् नैते गुणानगुणिनो महदादयो ये सर्वे मनः प्रभृतयः देवमर्त्याः आद्यन्तवन्त उरुगाय विदन्ति हि त्वामेव विमृश्य सुधियो विरमन्ति शब्दात् तत्तेर्हत्तमनमस्तुतिकर्म पूजा कर्म स्मृतिश्चरणयो श्रवणं कथायाम् संसेवया त्वयि विनीति षडङ्गया किं भक्तिजनः परमहंस गतौ लभेत। ॐ सर्वं श्रीनारायणार्पणमस्तु।